सहितं नमामि। नमो नमः सर्वेभ्यः। उत्तर प्रदेश संस्कृत संस्थानेन संचाल्यमानानां गृहे गृहे संस्कृतम् इति योजनान्तर्गतानां सरल संस्कृत शिक्षण कक्ष्याः शिक्षकाणां पठ्यया अस्मिन् प्रेरणासत्रे अहं नीलं श्रीवास्तवः अत्र उपस्थितानां सर्वेषां हार्दं स्वागतं वन्दनं व्याहरामि। वयं किमपि कार्यस्य आरम्भे ईश्वरस्य वन्दनं कुर्मः। अस्य सत्रस्य आरम्भः वयं मङ्गलाचरणेन सह कुर्मः। सरस्वती महाभागे विद्ये कमललोचने विद्यारूपी विशालाक्षी विद्यां देहि नमोस्तुते। सरस्वती वन्दनां कर्तुम् अहं मञ्जुलता भगिनीम् आह्वयामि। मञ्जुलता चौहान महोदया। भवत्याः ध्वनिः न आयाति मञ्जुलता भगिनी, अन्म्यूट् करोतु कृपया। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसारे परमा आद्यां जगद्व्यापिनीं वीणापुस्तके धारिणीमभयदां जड अन्धकारापहां हस्ते स्फाटिके मालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवती बुद्धिप्रदां शारदां बुद्धिप्रदां शारदाम्। धन्यवादः भगिन्यै अत्यन्तमधुरेण स्वरेण गीतवती। भाषा प्रसारण धर्मलीनं लौकिकं बुधभावितं संस्थानमेतत् जयतु भुवि उत्तरप्रदेशजम् अद्भुतम्। अस्माकं संस्कृत संस्थानं नित्यनिरन्तरं संस्कृतभाषायाः प्रचारप्रसाराय प्रयत्नशीलम् अस्ति। संस्कृत संस्थानस्य गाथा गातुम् अहं रीता महोदयां कारयामि। रीता महोदया अत्र आगत्य संस्थान गीतिकां करोतु कृपया। नमो नमः सर्वेभ्यो नमो नमः। श्रुतिसार भार विचार हारं ग्राहयत् प्रतिपलमलं निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलं ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयश्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् वसुधादिकविकमनीयरचना सारकङ्गुडिमन्दिरं भवभूतिपञ्चमवेद भारत भावभावनचन्दिरं कवि कालिदास
हास कलाकलापन् दर्शयत् कवि संसृतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् प्राकृतकवित्वविकाशकं मृदुपालिकाव्यविभावकं पुरुषार्थपथसंसर्जकं प्रादेशिकं गुरुदर्शकं भाषाप्रसारणधर्मलीनम लौकिकं बुधभावितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् योगप्रयोगपुरोहिता दिशु राष्ट्रवैभवरक्षकं निद्रानिमीलितचक्षुषां द्रुतमेव नेत्रविमोचकम् साहित्यदर्शनमूलभित्ति नवीन कविगुणशोधकं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम्। मधुरकण्ठेन गीतवती। धन्यवादः महोदयायै। धन्यवादः। अतिथिदेवो भव इति अस्माकं परम्परा अस्ति। साम्प्रतं तां परम्पराम् अनुसृत्य समागतेभ्यः अतिथेभ्यः स्वागतं कर्तुम् अहं किं नाम अस्ति अहं सन्ध्या महोदयां निवेदयामि यत् आगत्य स्वागतभाषणं प्रस्तुतु इति। अस्तु महोदय, धन्यवादः। सर्वेभ्यो नमो नमः। उत्तरप्रदेश संस्कृत संस्थानेन सञ्चालितायाः गृहे गृहे संस्कृतम् इति योजना अन्तर्गतानाम् अद्य प्रेरणासत्रे अहं सन्ध्या सादरं स्वागतं करोमि। अस्माकं सनातन संस्कृतिः यत् अतिथिदेवो भव इति एतदेव शास्त्रवचनं वयं परिपालयेम। अहम् अस्मिन् सत्रे विराजमानानां संस्कृत उपासकाः राष्ट्रकार्याय मनसा वाचा कर्मणा संस्कृत भाषां जनवाणीं कर्तुम् अस्माकं मध्ये समुपस्थिताः श्रीमन्तः प्रमोद पंडित महाभागाः। एते महोदयाः मूलतः महाराष्ट्रतः ऑटोमोबाइल इंजीनियरिंग मध्ये डिप्लोमा कृत्वा वृत्तिं कृतवन्तः। अनन्तरं वृत्तिं त्यक्त्वा सम्पूर्णं जीवनं राष्ट्रकार्याय समर्पितवन्तः। 97-9 वर्षात् पूर्णकालिकाः सन्ति। आरम्भे मध्यप्रदेशे छत्तीसगढ़ राज्ययोः संस्कृतभारत्याः क्षेत्रसङ्गठन मन्त्री इति दायित्वे आसन्। गतवर्षतः पूर्वी उत्तरप्रदेशे क्षेत्रस्य क्षेत्रसङ्गठन मन्त्री इति दायित्वे सन्ति। महोदयानां केन्द्रं लक्ष्मणपुरम् अस्ति। धन्यवादः। बहु सम्यक्तया उक्तवती। महोदयायै धन्यवादं वितनोमि। तस्मात् परम् एकं संस्कृतगीतस्य कृते अहं गीता भगिनीम् आह्वयामि। महोदया अत्र आगत्य संस्कृतगीतस्य प्रस्तुतिं करोतु कृपया। गीता वशिष्ठ भगिनी। नास्ति, अग्रे सारयतु। महोदय, अस्मिन् क्रमे अहं शिक्षणगत अनुभवं कथनाय गिरीश तिवारी महोदयम् आह्वयामि। धन्यवाद महोदय। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। जय श्री राम। मम नाम हरीश कुमार तिवारी।
अयोध्याजनपदे निवसामि। सर्वप्रथमम् अहं स्वविद्यालये गत्वा प्रधानाचार्य महोदया मिलितवान्। कक्षां चालयितुं वार्ताम् अकरोत्। स स्वसहमतिं प्रदानं कृत्वा अग्रिमवासरे उद्घाटनं कारयितुं स्वस्वीकृतिं प्रदानम्। अहम् अस्मिन् एव मासे 3 दिनाङ्कं स्वशिबिरस्य उद्घाटनं कृत्वा सर्वे छात्रान् संस्कृतभाषणाय आवश्यकी बिन्दून् ज्ञात्वा शिक्षणं करोमि। अहं स्फोरकपत्राणि माध्यमेन स्वकक्षां बहु सरलम् अकरोत्। यस्मात् कारणात् दैनिकी नित्यप्रयोगस्य शब्दावलीप्रयोगं कृत्वा बालानां स्वज्ञानं वर्धनं कुर्वन्ति इति मम अनुभवम्। सर्वेभ्यो नमो नमः। जय श्रीराम। धन्यवाद। धन्यवादः महोदयायै। अधुना काव्या मिश्रा अस्ति। आं महोदय। सर्वेभ्यो नमो नमः। प्रस्तुतिं करिष्यति काव्या। अत्र आगत्य स्वीयं गीतं प्रस्तौतु। सर्वेभ्यो नमो नमः। सुरसुबोधा प्रश्नं नोज्ञा ललिता हृदयारमणीया अमृतवाणी संस्कृत भाषा नैवा कृष्टा नच घटना नट घटना कवि को किलवा की विरचता रामा रमणीय कथा अतीव सरला मधुर मंजुला नैवा कृष्टा नच घटना धन्यवाद। बहु सुन्दरं शोभनं। भवत्याः गीतं श्रुत्वा वयं मुदिताः अभवाम। इदानीं कक्षागत अनुभवं कथनाय एकं छात्रम् आह्वयामि। सः अस्ति उदित तिवारी। उदित अस्ति न? आं महोदय। उदित आगत्य अनुभवं वदतु। आं सर्वेभ्यो नमो नमः। मम नाम उदितः। अहं स्नातक द्वितीयवर्षस्य छात्रोऽस्मि। अहं कर्णपुरे निवसामि। मह्यं संस्कृतं रोचते तु, किन्तु अहं पूर्वं वक्तुं न शक्नोमि स्म। सन्ध्या महोदया द्वारा सञ्चालितशिबिरे अहं बहु सरलमाध्यमेन संस्कृतं भाषायाः अध्ययनं कृतवान्। शिबिरे दैनिकवस्तूनां परिचयः, समयः, संख्या, गीतं, कथा इत्यादयाः अवगम्य शब्दकोशः वर्धते। सम्प्रति अहं किञ्चित् संस्कृते वक्तुं शक्नोमि। एतस्य कृते अहम् उत्तरप्रदेश संस्कृतसंस्थानम् एवं सन्ध्या महोदयां प्रति धन्यवादं ज्ञापयामि। धन्यवादः। सर्वेभ्यो नमो नमः। म्यूट् अस्ति भवती। धन्यवादः। पुनः एकस्य गीतस्य कृते अहम् एकां छात्राम् आह्वयामि। तस्याः नाम अस्ति नव्या निराली। आगच्छतु नव्या, गीतं गायतु। नव्या अस्ति न? जी। पावन बोधन वारिभिः संस्कृतलतिकां सिञ्चेम। पावन बोधन वारिभिः संस्कृतलतिकां सिञ्चेम। विद्यां हृद्यां वितरन्तो वरछात्रसन्ततिं तनुयाम। विद्यां हृद्यां वितरन्तो वरछात्रसन्ततिं तनुयाम। पावन बोधन वारिभिः संस्कृतलतिकां सिञ्चेम। वन्दित पंडित त्याग फलं ननु खादामोऽखिलमूलधनं। वन्दित पंडित त्याग फलं ननु खादामोऽखिलमूलधनं। शास्त्रीये पथि विचरन्तो महनीयास्तान् वरिवस्येम। पावन बोधन वारिभिः संस्कृतलतिकां सिञ्चेम।
पदवीरमणी मोहयति धार्मिकधिषणां वारयति गीतागानं कुर्वन्तो निजकर्तव्यान् न हि विचलेम पावनबोधनवारिभिः संस्कृतलतिकां सिञ्चेम धीरहिमालयधैर्यगुणं भीकरसागरगाम्भीर्यं धृत्वा हृदि ननु सुस्थिरतो बहुक्लेशपर्वतान् वृणुयाम पावनबोधनवारिभिः संस्कृतलतिकां सिञ्चेम संस्कृतलतिकां सिञ्चेम। धन्यवादः। बहु सुन्दरं शोभनं। यथा भवत्याः नाम सुन्दरमस्ति तथैव भवती गायति अपि। अधुना सः कालः समागतः यस्य कृते वयं प्रतीक्षारताः स्मः। अस्माकं मध्ये विराजमानाः सन्ति संस्कृतभारत्याः पूर्वी उत्तरप्रदेशस्य क्षेत्रीय संगठन मंत्री श्रीमन्तः प्रमोद पंडितवर्यः। अहं महोदयान् सादरं निवेदयामि यत् स्ववचोभिः अस्मान् उद्बोधयन्तु इति। महोदय म्यूट अस्ति भवान्, कृपया अनम्यूट करोतु। आम् आम् श्रूयते। आम् श्रूयते इदानीं। सर्वेभ्यः सेवकेभ्यः प्रणमामि। उत्तरप्रदेश संस्कृत संस्थान द्वारा या व्यवस्था संप्रति प्रचलति गृहे गृहे संस्कृतमिति अत्यंता उत्तमा योजना एषा। इमां योजनां सम्यक् कर्तुं भवन्तः सर्वेपि शिक्षकाः प्रयत्नशीलाः। अधिकाः अत्र शिक्षकाः दृश्यन्ते, छात्रापि सन्ति, कदाचित् द्वित्राः छात्रापि स्युः, परन्तु प्रायः सर्वे शिक्षकाः एव दृश्यन्ते। वयम् इमां योजनां चालयन्तः स्मः। परिश्रमेण संस्कृतं समाजं गत्वा पाठयन्तः अपि स्मः। अहं द्वित्रान् अंशान् वदामि। तन्नाम एतेषां शिक्षणोत्तर नाम 10 दिनात्मक अथवा 15 दिनात्मकः अस्माकं कक्षा तु समाप्ता भवति। अनन्तरम् एतेषां कृते अस्माकं कापि योजना चलति वा इति मम ऊहा, न जानामि। कारणं 15 दिनानि अथवा 10 दिनानि वयं सम्भाषणं पाठयित्वा अनन्तरं यदि एतेषां कृते अस्माकं हस्ते योजना न भविष्यति चेत् कृतम् अस्माकं यत् परिश्रमः अस्ति, कृतः यः परिश्रमः अस्ति तस्य तु नाश भविष्यति इति मन्ये। तस्मात् कापि एका योजना एतेषां कृते, तन्नाम ते अग्रे संस्कृतं स्वीकृत्य तेषां कृते साप्ताहिकी कक्षा नाम अनुवर्तन शिक्षण विषये अपि अस्माभिः किञ्चित् अवधानं दातव्यम्। कारणम् एते एव सर्वे, तन्नाम बालाः भवतु वा ज्येष्ठाः भवतु, एते एव अग्रे गत्वा संस्कृतकार्यं करिष्यन्ति, संस्कृतप्रचारं करिष्यन्ति। अस्माकं लक्ष्यं ते संस्कृतविद्वांसः भवतु, तन्नाम स भिन्नविषयः, परन्तु संस्कृतेन ते सम्भाषणं कुर्युः। सम्भाषण आरभ्य सम्भाषणात् ते शास्त्रपर्यन्तम् अध्ययनं कुर्युः इति अस्माकं योजना अस्ति। सरलमानक आधारेण ते संस्कृतं पठेयुः, ते पठन्ति अपि। तदर्थं शिक्षकस्य या सज्जता आवश्यकी तां सज्जतामपि वयं कुर्वन्तः स्युः। शिक्षकाः उत्तमा भवेयुः, तदर्थं प्रशिक्षणव्यवस्था अपि वयं कुर्वन्तः स्मः एव, नास्ति तत्र कोऽपि संशयः।
कारणम् इदं संस्कृतजनान्दोलनम् अस्माभिः एकदिननिमित्तं दिनद्वयनिमित्तं न करणीयम्। दीर्घकालपर्यन्तम् इमां योजनाम् अस्माभिः चालनीया अस्ति। अस्माकं लक्ष्यमस्ति पाठयेम संस्कृतं जगति सर्वमानवान्। सर्वमानवान् संस्कृतं पाठनीयं चेत् इदानीं यान् वयं पाठयन्तः स्मः ते अपि अग्रे गत्वा संस्कृतं पाठयेयुः इति धिया अस्माकं शिक्षकाणां छात्राणाम् उपरि तथा प्रीतिः अपि आवश्यकी, तथा शिक्षकस्य सज्जता अपि आवश्यकी। छात्राः त्रुटिं कुर्यात्। उदाहरणार्थं षष्ठी विभक्ति पाठयन्तः स्मः, वयं तो पाठयामः रामस्य पिता दशरथः, दशरथस्य पुत्रः रामः, रामस्य पुत्रः लवः, लवस्य पुत्रः रामः इति वयं पाठयामः। सरलमानकाधारेण वयं पाठयन्तः स्मः। परन्तु यदा कदा यदि कुत्रचित् शिक्षकः वदति गणपतिस्य मतस्य नाम पार्वती, तदा किं भविष्यति? तत् अनुचितमस्ति। शिक्षकः त्रुटिं न कुर्यात्, छात्राः त्रुटिं कुर्यात्। आदौ यथा माता भवति गृहे, माता शिशुं जलं पायितुं लघु चमसं नयति, तदा शिशुं किं वदति? जलं पिबतु इति वदति वा? न। माता किं वदति? माता वदति मम स्वीकरोतु, मम मम मम। मम इति जलं न भवति। परन्तु यदा शिशु नेत्रयोः पश्यति, माता स्वकीय ओष्ठयोः मेलनं करोति, अनन्तरं सः शिशु कर्णेन अपि शृणोति, कर्णयोः शृणोति अपि, सः पश्यति अपि शृणोति अपि। सः किं पश्यति? ओष्ठयोः मेलनं। किं शृणोति? मम। तदा सोऽपि करोति मम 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 इति। तदा माता आनन्दिता भवति, मम पुत्रः सम्भाषणस्य आरम्भं कृतवान् इति। परन्तु शिशु यदा भवति तदा मम उच्चारणे माता तु आनन्दिता भवति। सः एव बालकः वर्षद्वयाभ्यन्तरे अपि मम वदति चेत् माता किं करोति? एकां चपेटिकां स्थापयति, वदति जलं वदतु। अवगतं खलु? आशयः आदौ आरम्भे वयं यदा सम्भाषणं पाठयामः तदा छात्राः त्रुटिं कुर्वन्ति, चिन्ता नास्ति। ते निर्भीकतया सम्भाषणस्य आरम्भं कुर्युः। संस्कृतम् अत्यन्तं सरलम् इति तेषां भावः भवेत्। तदर्थमेव नाम पठितवान्, कृतवान्, गतवान्। प्रथमदिने एव वयं पाठयामः अकरोत्, अगच्छत्, अपठत्, अलिखत्, अखादत्। तदा किं तस्य का स्थितिः भविष्यति? विद्यालयेषु स्वतन्त्रताप्राप्तेः अनन्तरमपि व्याकरणमाध्यमेनैव पठन्तः सन्ति। कारणं ते इच्छन्ति संस्कृतं दूरे गच्छेत्। वयम् अस्माकं लक्ष्यं किमस्ति? संस्कृतभाषा अतीव सरला, अतीव मधुरा। रामः रामौ रामः इति न पाठयामः। प्रथमक्षणे एव मम नाम प्रमोदः, भवतः नाम किम् इति पाठयामः। अरे स वदति मम न, स वदति गणेशः, दीपकः, रामेशः, सुयशः। हे संस्कृतं सरलम् इति तस्य मनसि भावः आगच्छति। तथा नोन् टु अन्नोन्, यथा आङ्ग्लभाषायां वयं वदामः, ज्ञाततः अज्ञातं प्रति नेतव्यं, तथैव आदौ सरलं पाठयित्वा, सरलीकृतं न, सरलमानकाधारेण। शाम को दुग्धं ददातु इति सरलीकृतमस्ति। शाम को दुग्धं ददातु इति सरलीकृतं संस्कृतं न पाठयामः वयं सरलमानकाधारेण सायंकाले दुग्धं ददातु इति सरलीकृतमस्ति। मम नाम, भवतः नाम, भवत्याः नाम इति तु सरलमानकं। शास्त्राधारितं किं भवितुमर्हति? कानि शब्दानि अलङ्काराणि भवद्भिः इति प्रश्नं करोति चेत् उत्तरम् अरे अत्यन्तं कठिनं किं वदति अयं महोदय, वयं न जानीमः। प्रश्नः सः एव अस्ति, भवतः नाम किम्? परन्तु प्रौढत्वेन उक्तं कानि अक्षराणि अलङ्काराणि भवद्भिः इति। अस्माकं कार्यं सरलसंस्कृत आधारेण अस्ति।
तत् कार्यं वयं सरलतया सहजतया सुगमतया पाठयामः। तत् पाठयितुं यां योग्यताम् अस्माभिः सम्पादनीयाः तां योग्यतां तु अस्माकं सम्पादनीया एव। तदर्थम् अस्माकं शिक्षकाणाम् उत्तरप्रदेश संस्कृत संस्थानमपि अत्यन्त प्रयत्नशीलः अस्ति। तेषां सर्वेषां शिक्षकाणामपि प्रशिक्षणं कारयति एव। तत् कारणेन संस्कृतभारती सङ्घटनद्वारा अपि प्रशिक्षणकार्याणि चलन्ति। संवादशाला अपि अस्ति, संस्कृत सम्भाषणशिबिराणि अपि चलन्ति, प्रशिक्षणवर्गाः अपि चलन्ति। यथा संस्थानेन अहं चिन्तयामि एतेषु दिनेषु संस्थानम् अपि प्रशिक्षणवर्गस्य आयोजनं कृतवान् अस्ति आवासे इति मन्ये। मम तथा सम्यक् ज्ञानं नास्ति, परन्तु कारणम् इदानीं संस्कृतविषये जनानां मनसि महती श्रद्धा निर्माणं जायमाना अस्ति। कथम् इदानीम् IIT पश्यतु, IIT कर्णपुरे, अत्र MNIT अस्ति प्रयागराजे। तत्र प्रयागराज्ये तु क्रेडिट् कोर्स् रूपेण तैः संस्कृतं स्वीकृतं। नाम यदि भवान् भवती संस्कृतं पठति चेत् तस्य अङ्कः तत्र ते गणनां कुर्वन्ति अङ्कानां। MNIT भवतु वा विश्वेश्वरय्या MNIT अस्ति, NIT अस्ति नागपुरे, तत्रापि क्रेडिट् कोर्स् रूपेण आरब्धमस्ति। IIM मध्ये संस्कृतं पाठयन्तः सन्ति जनाः इदानीं। किमर्थं? कारणं संस्कृते यत्किमपि जगति अस्ति तत् सर्वं संस्कृते अस्ति। तदर्थम् उत्तरप्रदेश सर्वकारेण अत्यन्त उत्तमा योजना आरब्धा अस्ति। गृहं गृहं संस्कृतं। तत्र भवन्तः सर्वे परिश्रमं कुर्वन्तः सन्ति। निश्चयेन अत्यन्त भवतां सर्वेषां महान् परिश्रमः अस्ति। परन्तु तत्र इतोपि एका योजना कुर्वन्तु। यदि अस्माकं परिश्रमम् अधिकं कालं यावत् तथैव श्रद्धया भवेत्, तदर्थम् अनुवर्तनशिक्षणविषये अपि अस्माकं कापि योजना भवति चेत् उत्तमम्। उदाहरणार्थं ते संस्कृतछात्राः सन्ति, सम्भाषणशिबिरोत्तरानन्तरं तेषां संस्कृतकक्षा कथं भवितुमर्हन्ति, तदर्थम् अस्माभिः बह्व्यः बहूनि सङ्घटनानि इदानीं संस्कृतजगति कार्याणि कुर्वन्तः सन्ति। तैः साकं ते मिलेयुः। उदाहरणार्थम् अत्र संस्कृतं सः 10 दिनानि 12-15 दिनानि पठितवान्। अनन्तरं गृहे प्रतिदिनं सः संस्कृतस्य एकं श्लोकं वा एकं सुभाषितं वा गीतायाः श्लोकद्वयं प्रतिदिनं यदि पठति चेत् 700 श्लोकाः सन्ति। सम्पूर्णवर्षस्य गीतायाः अध्ययनं करोति, पूर्णं करोति, गीतायाः पठनं करोति। तथा अस्माकम् एकं यदि चिन्तनं भवति चेत् अत्यन्त उत्तमं। पश्यन्तु, यः एव लोकसभायां कश्चन अनुभवः आगतः, तन्नाम कश्चन संस्कृतभाषाविरोधी सांसदः, सः साक्षात् उक्तवान् कि संस्कृतनिमित्तं सर्वकारः किमर्थं धनं सर्वत्र ददति, एतत् टैक्स् पेयर् जनानां धनम् अस्ति, भवन्तः संस्कृतनिमित्तं किमर्थं वृथा व्ययं कुर्वन्ति इति केन्द्रसर्वकारं प्रति तेषां कथनमस्ति। तत् महत् सौभाग्यवशात् अस्माकं लोकसभायाः ये अध्यक्षाः सन्ति तैः उक्तं, भारते 22 भाषाः सन्ति, तासु एका संस्कृतमस्ति। तैः मञ्चे उपविश्य, नाम कश्चन लोकतान्त्रिकी प्रक्रियायां संवैधानिकपदे स्थितः कश्चन जनः तत्र यः उक्तवान् संस्कृतं तु भारतस्य मूलभाषा इति। पश्यन्तु, इदानीम् अस्माकं सर्वेषां शिक्षकाणाम् उपरि अस्माकम् एकं महत् उत्तरदायित्वम् अस्ति। संस्कृतं जनभाषा भवेत्, सर्वेषां मुखात् संस्कृतं निस्सरेत्। तदर्थम् अस्माभिः सर्वैः प्रयत्नः करणीयः एव। भवन्तः सर्वे अत्यन्त कुशलतया तं प्रयत्नं कुर्वन्तः सन्ति। भवन्तः सर्वे साधुवाद प्रियाः। तदस्ति खलु, भगवतः दत्तं कार्यम् इति। अस्माकं कृतं पुण्यम्, एतद् गतजन्मनि अस्माभिः कृतपुण्यकार्याणि सन्ति अस्माभिः। तदर्थम् अस्मिन् जन्मनि संस्कृतकार्यं कर्तुं वयम् आगताः। भवतु नाम तन्निमित्तं किमपि धनं सर्वकारः ददाति, स भिन्नविषयः। परन्तु मया अपि स्वीयेन चिन्तनीयं, यदि अहं संस्कृतकार्यं कुर्वन् अस्मि चेत् मया प्रामाणिकतया तत् कार्यं करणीयं। प्रामाणिकतया वयं कुर्वन्तः स्मः एव। इतोपि यत् अहं दातुं मम दायित्वम् अस्ति तदहं ददामि वा इति सर्वैः चिन्तनं कृत्वा स्वीयं जीवनम् अत्यन्तं भाग्यशालीं मन्यामहे। वयं संस्कृतकार्यार्थं वयं स्मः।
संस्कृतकार्यम् इतोपि अग्रे भवेत् तदर्थं वयं सर्वे प्रयत्नशीलाः स्मः। इतोपि अस्मिन् एकजन्मनि न, यदा यदा जन्म भवति तदा तदा संस्कृतकार्यं कर्तुं वयम् उद्युक्ताः भवामः इति अस्माकं चिन्तने भवेत्। तदस्ति अपि इति उक्त्वा विरमामि। जयतु संस्कृतं, जयतु भारतं। भवन्तः माम् अत्र आहूतवन्तः, मां धैर्येण श्रुतवन्तः, तदर्थं सर्वेषां धन्यवादः। महोदयेन उत्कृष्टं ज्ञानं प्रदत्तम्। अस्मान् सर्वान् बहु सम्यक् रूपेण भवन्तः उद्बोधितवन्तः, स्वीयैः वचोभिः अनुगृहीतवन्तः। अहं भवतः कृते साधुवादनं समर्पयामि, हृदयतरेण आभारं प्रकटयामि। बहुशः धन्यवादाः। अधुना अस्मिन् सत्रे छात्राः उपस्थिताः सन्ति। यदि कोऽपि छात्रः स्वस्य प्रस्तुतिं दातुम् इच्छति तर्हि वदतु, अन्यथा अग्रे चलामः। कोऽपि अस्ति? नास्ति। सार्थकः अस्ति किम्? सार्थक नास्ति। अस्तु, अधुना सत्रमिदं सम्पूर्तिं प्रति याति। अहं सर्वेषां कृते आभार प्रकटयितुं मञ्जुलता भगिनीम् आह्वयामि। कृपया आगत्य धन्यवादज्ञापनं करोतु इति। मञ्जुलता चौहान महोदय। आगच्छामि। पाठयेम संस्कृतं जगति सर्वमानवान्, प्रापयेम भारतं सपदि परं वैभवं, सपदि परं वैभवं। सर्वेभ्यः नमो नमः। अहम् उत्तर प्रदेश संस्कृत संस्थानस्य प्रशिक्षिका डॉक्टर मंजुलता चौहान गृहे गृहे संस्कृत योजना अंतर्गते समायोज्यते एतस्मिन् प्रेरणासत्रे समुपस्थितानां सर्वेषां सादरं धन्यवादं ज्ञापयामि। सर्वप्रथमम् अहम् उत्तर प्रदेश संस्कृत संस्थानस्य निदेशकः श्रीमन्तः विनय श्रीवास्तवः महोदयेभ्यः सादरं धन्यवादं ज्ञापयामि। मुख्य अतिथिरूपेण अस्माकं मार्गदर्शनेन कृतवन्तः, अस्मान् बोधितवन्तः माननीयः सम्माननीयाः परम आदरणीयाः मुख्यातिथि महाभागाः श्रीमन्तः प्रमोद पंडितः महोदयेभ्यः अहं सादरं धन्यवादम् अर्पयामि। समय समय स्वैः उद्बोधनैः अस्मान् बोधयन्ति, अस्माकं मार्गदर्शनं कुर्वन्ति। समुपस्थितेभ्यः समन्वयकेभ्यः मान्यः श्रीमन् धीरज मैठानी महोदयेभ्यः, श्रीमन्तः दिव्य रंजन महोदयेभ्यः, सुश्री राधा महोदयाभ्यः, श्रीमती डॉक्टर स्तुति गोस्वामी महोदयाभ्यः, श्रीमन्तः डॉक्टर अनिल कुमार गौतम महोदयेभ्यः, गोष्ठी संचालनं कृतवती श्रीमती नीलम श्रीवास्तवः, संस्थान गीतिका रीता यादवः, स्वागत भाषणं संध्या गुप्ता, संस्कृत गीतं काव्या नव्या निराली च, अनुभव कथनम् उदित तिवारी। सादरं धन्यवादं ज्ञापयामि। प्रेरणासत्रे अस्मिन् स्वकीयं बहुमूल्यं समयं कल्पितेभ्यः सर्वेभ्यः अस्माकं प्रशिक्षकाः प्रशिक्षिकाणां परतया सादरं धन्यवादं। नमो नमः। भवती बहु सम्यक्तया सर्वेषां कृते धन्यवादं ज्ञापितवती। अहमपि भवत्याः कृते धन्यवादम् आविष्करोमि। इदानीं शान्तिमन्त्रः भविष्यति, तत्पश्चात् सत्रस्य समाप्तिर्भविष्यति। शान्तिमन्त्रस्य कृते अहं सुनीता कुमारी भगिनीम् आह्वयामि। कृपया आगत्य शान्तिमन्त्रं करोतु। सुनीता कुमारी। महोदय। सर्वेभ्यो नमो नमः। ग्रामे ग्रामे नगरे नगरे विलसतु संस्कृतवाणी, सदने सदने जन जन बदने जयतु चिरं कल्याणी। ग्रामे ग्रामे नगरे नगरे विलसतु संस्कृतवाणी,
सत्यशील सौंदर्य समीरा ज्ञान जला गति सारा छल छल कल कल प्रभतु दिशि दिशि पावन संस्कृत धारा ग्रामे ग्रामे नगरे नगरे विलसतु संस्कृत वाणी सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। धन्यवादः। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। धन्यवादः। पुनर्मिलामः। धन्यवादः सर्वेभ्यः।